आकाशवाणी दिल्ली अस्ति। संस्कृतसौरभं कार्यक्रमस्य अन्तर्गते भवतां शृण्वन्तु भेटवार्ता। विषयः अस्ति भारतीयसंस्कृतेः समन्वये दृश्यकाव्यम्। अद्य मया सह वार्तालापं कर्तुं प्रोफेसर् राजेन्द्रकुमार हिन्दूमहाविद्यालयस्य साहाचार्या सन्ति। अहं डॉक्टर लक्ष्मी भट्ट। नमस्कारः महोदयः। धन्यवादः। नमस्कारः। अस्तु, यथा भवन्तः जानन्ति एव यत् अस्माकं जीवने काव्यस्य महत्त्वम् अस्ति, तर्हि अस्माकं भारतीयसंस्कृतेः समन्वये दृश्यकाव्यं का भूमिका अस्ति? किञ्चित् प्रकाशं कुर्वन्तु महोदय। महोदय, सम्यक् प्रश्नः अस्ति। यतोहि समाजस्य समन्वये, परिवारस्य समन्वये, राष्ट्रस्य समन्वये आम्, संस्कृतस्य नाटकस्य दृश्यकाव्यस्य च निर्माणं कृतं। तत्र आरम्भे मुनिना भरतेन यदुक्तं, दुःखार्तानां समार्तानां शोकार्तानां शोभनं विनोदजननं लोके काव्यमेतद् भविष्यति। प्रथमस्तु तत्र प्रयोजनम् आसीत् यत् ये च समाजे येन केन प्रकारेण दुःखार्ताः सन्ति तेषां विनोदं, दुःख अपहरणं च। अपरं यत् विनोदस्य अवकाशः न प्राप्यते, तत्र आगत्य दर्शनेन, नाट्यदर्शनेन, कथाश्रवणेन तेन प्रकारेण आनन्दं प्राप्नुवन्ति। अत एव आरम्भकाले नाट्यानाम् आविर्भावं जातम्। यतोहि आरम्भकाले वेदः एव केवलम् अध्ययनस्य, ज्ञानस्य उपायः आसीत्। परं सर्वेषां कृते तत् सुलभं नासीत्। अत एव बहुजनाः ये आसन् ते ज्ञानरहिताः। तथैव कथं केन प्रकारेण तं ज्ञानं प्रदानं भवेत् इति चिन्त्य बहुविधं दृश्यकाव्यस्य निर्माणं जातम्। अस्तु, बहु शोभनं महोदय। तत्र एकः प्रश्नः जायते यत् वर्तमानसमये दृश्यकाव्यं कुत्र कुत्र दृश्यते? सम्प्रति वर्तमानकाले यादृशं पूर्वं दृश्यकाव्यं स्वरूपम् आसीत् तद्रूपं तु न प्रतीयते। परं तस्यैव विशालरूपः अत्र अस्ति यत् चलचित्रम्। आम्, चलचित्रं तु व्यापकरूपेण तत्र प्रस्तूयते। इदानीं सर्वे जनाः तत्र बहु पश्यन्ति। एवमपि दूरदर्शने अपि यत् किमपि कार्यक्रमं चलति तदपि सम्प्रति तस्यैव रूपः अस्ति। परं तस्मात् पूर्वं यत् किमपि नाट्यस्य रूपम् आसीत् तस्य दर्शनं जनाः कर्तुं न इच्छन्ति। अनेन कारणेन यत् थियेटर् रूपेण मध्ये किमपि चलति स्म, तत्र तु प्रत्यक्षरूपेण तत्र अभिनयं भवति। परं जनाः उत्सुकाः न भवन्ति। यतोहि चलचित्रं तु किमपि परिमार्जितं रूपम् आसीत्, अस्ति अपि। अत एव रूपं तदेव दर्शनीयम्। अनेन कारणेन अस्य रूपः सम्प्रति बहु प्रचलन्ति। परमत्र एका समस्या वर्तते। का समस्या? समस्या यद् वर्तते, यत् किमपि समन्वयस्य आधारः नाट्यम् आसीत्, सम्प्रति समन्वयस्य आधारः चलचित्रं नास्ति। चलचित्रं तु केवलं मनोरञ्जनस्य साधनमेव अस्ति। सत्यं। परं नाट्यस्य यद् रूपम् आसीत् तत्र तु समन्वयम् आसीत्। यतोहि ग्रामे एकत्र भूत्वा जनाः तत्र तिष्ठन्ति, ते वार्तालापं कुर्वन्ति, ते परस्परं संवादं कुर्वन्ति। यथा किमपि दुःखमस्ति तस्य आदानं प्रदानमपि भवति, दुःखनिवारणमपि भवति स्म। परं सम्प्रति चलचित्र यदि माध्यमेन दृश्यते तत् दुःखनिवारणं नास्ति, संवादमपि न भवति, केवलं मनोरञ्जनं भवति। तदनन्तरं यत् किमपि दृश्यते तत्र अनुकरणं कुर्वन्ति जनाः, तदेव अनुकरणं कुर्वन्ति। तस्मात् कारणेन समन्वयं विघटनं जातम्। अनेन कारणेन यत् किमपि सम्प्रति भवति तत्र
दृश्यते नुक्कर् नाटकरूपेण चलति सम्प्रति। आम् आम्। तत्र नुक्कर् नाटकम् इति अभीष्टं तं दृष्ट्वा च जनाः तम् आकर्षयति। तत्र तु उत्सुकाः भवन्ति अपि, तस्य आचरणमपि कर्तुम् इच्छन्ति। परं ये केचन केवलं तत्रैव गच्छन्ति, तेषां पार्श्वे अवकाशः नास्ति एतद् दृश्यकाव्यस्य दर्शनस्य। आम्, एवं भवति एव महोदय। तर्हि दृश्यकाव्यस्य समाजस्य उपरि दृश्यकाव्यस्य कः प्रभावः भवति? बहु शोभनं प्रश्नमस्ति। यतोहि दृश्यकाव्यस्य मुख्यप्रयोजनमस्ति अनुकरणम्। यदि कश्चित् दृश्यकाव्यं पश्यति तर्हि तं दृष्ट्वा जनः ये किमपि सुकरमस्ति, शोभनमस्ति, तस्य अनुकरणम् इच्छति। तत्र स्मरणम् आगच्छति यथा पूर्वं वयं पश्यामः यत् रामायण इत्यादि भवति स्म पूर्वकाले। तर्हि तं दृष्ट्वा जनाः यद् तत्र आदर्शाः भवति स्म पूर्वं, रामस्य आदर्श, लक्ष्मणस्य आदर्श, तदपि अनुकरणीयः। सम्प्रति अपि इदानीं तु सा प्रथा यथा रामलीला इत्यादि, सा प्रथा लुप्तप्रायः भवति। लुप्तप्रायः प्रतीयते। कारणमस्ति यत् अहं मन्ये यत् यदि व्यवसायेन सह किमपि योजनं न स्यात् तर्हि सा व्यवस्था लुप्ता जाता। परम् अस्य बहु प्रयोजनम् आसीत्। यतोहि बालः यदि तत्र गत्वा पश्यति कि किं भवति तत्र रङ्गमञ्चे, तर्हि सः रामस्य अनुकरणं करोति। तर्हि रावणस्य अनुकरणं न करोति। अनेन मठेनपि उक्तं यत् रामायणस्य अभिनयस्य अनन्तरं कोऽपि तत्र यं न कथयति गृहं गत्वा वा तत्र रामायणम् आचरोति, रामम् आचरोति, न कथयति। परं स्वयं ये तत्र पश्यन्ति ते गृहं गत्वा रामादिवत् आचरणं कुर्वन्ति, न रावणादिवत्। समाजे दृश्यकाव्यम् एतत् सन्देशमपि प्रसारयति कि समाजस्य एका व्यवस्था अस्ति, तां व्यवस्थाम् और बालानां कृते सुसंस्कार प्रदानाय अपि अनेन यतोहि तत्र दृष्ट्वा यदि रामः रङ्गमञ्चे पितरं सदाचारं करोति, अन्ये जनां ऋषिमपि सदाचारं करोति, गुरुं प्रति सदाचारं करोति, तर्हि बालः अपि गृहं गत्वा तदेव आचरति। यदि बालः रामायणं पश्यति, रामलीला पश्यति, तर्हि गृहं गत्वा रावणम् अन्वेषयति, यतो तं ताडयामि, एषः तु समाजे उचितः नास्ति। एतत् तु संस्कृते एव प्रसारः वर्तते। अनेन कारणेन सर्वेषां समन्वयं तत्र दृश्यते। आम्, बहु शोभनं महोदय। एकं प्रश्नम् अपि इतोपि जायते, यथा दृश्यकाव्यस्य अन्य किं नाम भवितुं शक्नोति? यथा सर्वे जनाः तु न जानन्ति यत् दृश्यकाव्यं किं नाम अस्ति। वर्तमान परिप्रेक्ष्ये वयं कथं जानीमः यत् एतत् दृश्यकाव्यम् अस्ति? दृश्यकाव्यस्य मुख्यं प्रयोजनमस्ति यत् यं दर्शनमपि भवति, यं श्रवणमपि भवति, उभयोः यत्र एकत्र रूपेण कर्तुं शक्यते तद् ज्ञानमपि दृश्यकाव्यम् उच्यते। अनेन कारणेन श्रव्यकाव्यस्य अनन्तरं दृश्यकाव्यस्य महत्त्वम् अधिकं जायते। तदेव यदि भवती तत्र श्रुतवती यत् यत्र लिखितं कि दृश्यकाव्यम् उत्तमम् अस्ति। आम्, दृश्यकाव्यम् उत्तमम् अस्ति। यतोहि द्वि इन्द्रियाणाम् आकर्षणं तत्र भवति, श्रोत्रेण और चक्षुन्द्रेण। अनेन विसर्पणं न भवति, इतोपि विघटनम् अपि न भवति, ध्यानाकर्षणं सञ्जायते। भवती यत् शृणोति, यदा कश्चित् मोबाइल मध्ये पश्यति, अद्य कश्चित् चलचित्रे मध्ये अपि पश्यति, यत्र एतस्य सम्यक् रूपमस्ति यत् वर्गकक्षा, तत्र तु शिक्षकः अपि भवति, कृष्णपट्टः अपि भवति, तस्मिन् अपि
लेखनं भवति हम्म, तर्हि छात्राणाम् आकर्षणम् अधिकं भवति। अधिकं भवति। यदि केवलं श्रवणं भवेत् हम्म, तर्हि तु छात्रः शयनं करोति, किमपि अन्यं करोति, आम्, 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 यदा कदापि भोजनमपि करोति, आम्, आम्, तत्तु उचितं नास्ति, नास्ति। हाँ। अनेन दृश्यकाव्यम् हम्म, अस्यापि रूपेण हाँ, अस्ति। हाँ। और तस्य प्रभावः अधिकः जातः। अधिकः जातः, तस्य प्रभावः बहु अधिकः जातः। यदि वयं पश्यामः साक्षात् पश्यामः तर्हि तु तत्र ध्यानाकर्षणं बहु अधिकं जायते, भवति, हाँ। बहु जायते। दृश्यकाव्येन कः लाभः? दृश्यकाव्येन सर्वप्रथमः लाभः यत् अस्ति हम्म, कि समाजे बहुजनाः तत्र एकत्रीकरणं तां प्रति अभिनयपूर्वेण एकाकी व्यवस्था अस्ति वर्तमानसमये। एकाकी व्यवस्था आम अस्ति। भवन्तः पश्यन्तु समाजे कि जनः एकः तस्य उपरि रोगाः अपि आगच्छन्ति यदि एकाकी कोऽपि निवासं करोति, यतोहि सङ्घटनं न भवति जनानां मध्ये। तो तस्य कारणं किं महोदय? कोऽपि लाभः अस्ति दृश्यकाव्यस्य समाजस्य उपरि? एवं यदि जनाः एकत्रीभवन्ति तर्हि सम्प्रेषणं श्रेष्ठं भवति। अल्पश्रमेण बहु सम्प्रेषणं सम्भवति। यदि काचित् शिक्षा दातुं तत्र इच्छति तर्हि तं सरलरूपेण प्रेषणं भवति। यदि भवान् किमपि स्वच्छीकरणं करोति तर्हि एकत्र रूपेण सम्यक् रूपेण तत्र जनाः सन्ति, ते सरलरूपेण एतत् कर्तुं शक्नुवन्ति ते। अत एव यदि किमपि सन्देशं रङ्गमञ्चेन दातव्यं तर्हि तस्य स्वीकार्यता बहु जायते। यतोहि एकः नेता अस्ति, यदि सः मञ्चे आगत्य किमपि एकं कूडा उत्थाय स्थापनं प्रेक्ष्यति तर्हि सर्वे जनाः एकमेकं कार्यं करोति, तदेव अनुकुर्वन्ति। एतत्तु तस्य लाभः एव अस्ति। अनन्तरं मनोरञ्जनं तु अस्ति एव। यतोहि जनाः दिवसपर्यन्तं कार्यं वहति, तेन कारणेन दुःखं वहन्ति, तत्र गत्वा सायङ्काले आनन्देन पश्यन्ति। यदि आनन्दं भवन्ति तर्हि रात्रौ विश्रामः जायन्ते। आनन्दरहितः जनः रात्रौ न शयते। और यदि विश्रामः सम्यक् न भवति तर्हि रोगाः आगच्छन्ति। निश्चितरूपेण अनेन नाट्यं रोगनिवारणमपि व्यवस्था अस्ति। अत एव अस्य विकासाय बहुविधं प्रयासः करणीयः। अस्तु महोदय, बहु शोभनं। भवन्तः इदानीं सुन्दरवार्तां कृतवन्तः। इयं कार्यक्रमस्य भेटवार्ता सम्पन्ना। मया सह एसोसिएट् प्रोफेसर् राजेन्द्र कुमार आसन्। नमस्कारः।